नमः सर्ववेदान्त सम्पत्तये नमः वर्णकृतस्थलायै नमः सारविद्यायै नमः सदाशिवायै नमः शिवायै नमः दुर्गस्सामरूपिणी नमः ओम समाजगतप्यात्ताय नमः नमः प्रियाय नमः करुणाय नमः करुणाय नमः उपसक्कलकाञ्चदाय नमः उपसक्कलकाञ्चदाय नमः नमः विष्णुये नमः आनवादिकाय नमः आनवादिकाय नमः लक्ष लक्षणयोगाध्याय नमः धनात्मये नमः समानगतिदाकाराय नमः नमः शेषराशि संक्षेपाय नमः नमः योगनिदानाय नमः ज्ञानचक्रे नमः धारायते नमः चित्रोविन्ये नमः चित्रोविन्ये नमः त्रिगै नमः मानवे नमः मदमत्तिन्ने नमः योगवास्तये नमः भक्तिजाय नमः वासभक्तिजाय नमः निरोगितात्मजाय नमः श्रुतिकारि सर्वदा कृतये नमः ज्योतिर्विदये नमः जीविकाय नमः जीविकाय नमः మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి. లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో అవ్వండి. అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.